वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रहृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपत्तित्राणहेतवे। बृहस्पतिः दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वपः सर्वतो विभुः। सर्वेशः सर्वदा पृष्ठः सर्वगः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता।